दशकम् 72 अक्रूरागमन। कंसोऽथ नारदगिरा व्रजवासिनं त्वामाकर्ण्यदीर्णहृदयः स तु गान्धिनेयम् आहूय कार्मुकमखच्छलदो भवन्दमानेदुमेन महिनो दहिनाथ शायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाक्षिदिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वामानन्दभारमधिपूरितरम्बभार सोऽयं रथेन सुहृदी भवदो निवासं गच्छन् मनोरथगणां स्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदभिव्यजानात् द्रक्ष्यामि वेदशतगीतगदिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेय किं वक्ष्यते स खलु मां क्वनु वीक्षित स्यादित्थं निनाय स भवन्मयमेव मार्गम् भूय क्रमादभिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दद भवद्विहृदि स्थलानि पांसुष्वेष्टद भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तदा विजादा एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद् ददर्श पशुदोहविलोकलोलं भक्तोत्तमा गतिमिव प्रतिपालयन्तं भूमन् भवन्दमयमग्रजवन्दमन्तर्ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्दम् सायन्दनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुजिराम्बरलोभनीयौ नादिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दूरात्रता समवरुह्य न मन्दमेन मुत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहान्निनेथ नन्देन सागममिदादरमर्चयित्वा तं यादवं तदुदिदां निशमय्य वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुद चन्द्रपगागृहे नु राधागृहे नु भवने किमु मैत्रविन्दे धूर्तो विलम्बद इति प्रमदाभिरुच्चैराशङ्कितो निशि मरुत्पुरनाथपायाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।